त्वमजा श्रीगर्भधम्मा ॐ अम्बे अम्बिके कालिके लमानयते कश्चन शास्त्रे स्वगाः सुभद्रिकान् पियाम्बे लवासनिम्मा हरि ॐ स्वस्ताय स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टानेभ्यः स्वस्ति न बृहस्पतिर्दधातु प्रेगादसर्वामारताः प्रगणवात्ताराः शोभाञ्जावाना वेदान्ते क्व जगमायाः अवनेजरामानवाः शोरादक्षसा विसवेना देवा भवसागमानेह भदराङ्कारलब्धः श्रलयामदेव भदरां वसियमाक्षाभक्षायतराः यस्तेरङ्गस्त्वष्टवाङ्गं स्वस्तानो भव्याजमाहिदेवाहेत यदायः स्वतमेन सारदो भान्ति देवाः जठरानश्चकराजरस धनो नामः पुतरासायधरापितरो भवन्ति मानो मधियारेखाता निर्गन्तः आदिर्गभ्यो राजतिरन्तरिक्षमादितिर्माता स्वपिता सपुत्रः विषवेदेवा आदितेः पञ्चजना आदिर्जातमादिर्जारितवामः शान्तिरन्तरिक्षगो शान्तिः प्रदवे शान्तिरापः शान्तिरामदयः शान्तिः वनस्पतयः शान्तिर्विश्ववेदेवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः रमेहस ततो न अभयं कुरु शरणः गुरुप्रजाभ्यो भयन्नः पशुभ्यः विषवानि देवा सवितर्तरेता निपराशोभा जदभदरान्तन आशुवा ॐ श्रीमन्महागणाधिपतये नमः एतदे नमस्य कृत्या चलिए जडाभ्यां नमः उमामहेश्वराभ्यां नमः वारिहिरण्यगर्भाभ्यां नमः सचे पुरन्दराभ्यां नमः मातापितृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः वास्तुदेवताभ्यो नमः स्थानदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वाभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः एतत् कर्म प्रधान देवताभ्यो नमः श्रीमन्महागणाधिपतये नमः एतद् नमस्कृत्य हाथ जोड़ हाथ जोड़
हाथ जोड़ करके फिर गणेश जी शब्द भी देवता के ध्यान कर जाए। ओम सोमुखस्ते कदंतश्च कपिलो गजकर्णका लंबोदरश्च विकटो विघ्ननाथो विनायका धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो द्वादशैतानि नामानि यपदे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तास्सर्जायते शुक्लाम्बरधरं देवां ससेवरं तरुर्भुजां प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अविच्छेद्यार्थशब्दार्थं पूजिताय सुरासुरैर् सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये गौरी नारायणे नमस्तुते। सर्वदा सर्वकारेषु नास्ति मङ्गलम् येषां भजस्तु भगवान् मङ्गलाय तनोहरि तदेवालगना सुधीरां तदेवा तारावलं चन्द्रवलं तदेवा विद्यावलं देवबलदेवा लक्ष्मी पते ते स्मरामि लक्ष्मी पते ते गृहगा स्मरामि लाभस्तेषां जयस्तेषां कृतस्तेषां पराजया येषामिन्देवरस्याम हृदयस्थो जनार्दना यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरा तत्र श्रीर्विजयोर्भूमे ध्रुवानेतिर्मतिर्मम अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभयुक्तानां योगक्षेमं वहाम्यहम् स्मृते सकलकल्याणं भाजनं मित्रजायते पुरुषं तमजं नित्यं व्रजामहे शरणं हरिं सर्वेष्वारम्भकारेषु त्रायस्त्रे भुवनेश्वरा देवादिसन्तु न सिद्धे ब्रह्मेशान जनार्दना विश्वेशं माधवं दण्डं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिका वक्रतुण्डमहाकाय कोटि सूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकारेषु सर्वदा विनायकं कुरुं भानो ब्रह्मा विष्णु महेश्वरा सरस्वती प्रणम्यातु सर्वकामार्थसिद्धये मङ्गलकामार्थसिद्धये पूजाकाल्यार्थसिद्धये प्रासिद्धामसिद्धये